नमस्कारोस्तु मित्राणि, इदानीम् अहं क्रीडामि एमोङ्ग् आस् इति। मया एमोङ्ग् आस् पूर्वं तु न क्रीडितं वर्तते, तर्हि प्रथमवारमेव क्रीडामि। कथं क्रीडितुं शक्यते तदपि न जाने, तर्हि संस्कृतेनैव वदामि। संस्कृतशिक्षणमपि भवति, वाक्कौशलमपि वर्धते, तदेव कर्तव्यमत्र। कथं क्रीडनीया क्रीडा वर्तते इत्यपि अहं पश्यामि अत्र। अत्र लिखितमस्ति यत् एवं वर्तते, कपटस्य क्रीडा, कपटस्य ततश्च सामूहिकक्रीडा वर्तते तत्र, एवं तोपि जाने। ततश्च जनसंख्या कथा भवितुमर्हति अत्र, एवं नियन्त्रणस्य कृते, एवञ्च अत्र किञ्चित् वर्तते दत्तं, काचित् वार्ता अत्र दत्ता वर्तते, तदपि पठामि इदानीम् ईषद्। एवमेव तत्तु बुध्यते एव, एवञ्च एवमपि बुध्यते। यदाहम् अतीव कनिष्ठा आसं, तदा तु किं करोमि स्म यत् पूर्णतया नेक्स्ट् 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 इति कृत्वा क्रीडामि एव। तर्हि अहम् इदानीमपि तथैव करोमि। अहं चिन्तयामि यत् एतस्मिन् क्रीडने तथा काठिन्यं तु न भवति, परं अस्तु तर्हि क्रीडामि। अन्तर्जालीयमाध्यमेन एव क्रीडनं भवेत् अद्य। आं सार्वजनिकमेव क्रीडामि, अस्मिन् सार्वजनिके तत्र वितरकाणि एव अन्वेष्टव्यानि इति मन्ये। किम् अभवत् भो? अरे अरे, किमपि न दृश्य। आम् अत्र अष्टजनाः सन्ति। भोः नामानि एव दृष्ट्वा अहं चिन्तयामि कथं कथं वर्तते अत्र समूहाः। आम् निम्म किन्तु क्षम्यतां, रुग्णाग्रस्तो अहम् अस्मि, किन्तु अस्मिन् तु केवलमहमेव तिष्ठामि। अत्र निम्मा कोऽस्ति इति अपि न जाने। तिष्ठतु, अहम् एतस्मिन् न क्रीडामि। कथं करणीयं भो? ए तस्मिन् जनबाहुल्यं स्यात्, तत्रैव क्रीडामि अहम् इति चिन्तयामि। भो किं भवति, मम अन्तर्जालीय गतिस्तथा समीचीना न वर्तते इति प्रतिभाति, परमपि अत्र तस्मिन् नैव भवितुमर्हति। चतुर्जनाः सन्ति अस्मिन्, जनानां चत्वारो वर्तते। अस्तु, अस्मिन्नेव क्रीडामि, किं भवति इति न जाने। परं नवजनानां नव, अस्तु अस्तु, इदानीं प्रारभ्यते इति मन्ये। किमर्थं शीघ्रं शीघ्रमेव चलति एषः? नीलवर्णो वर्तते मम एषः। अरे भो, कदा प्रारभ्यते? नमो नमः, नमो नमः इति वदामि अहमेव। इम्पोस्टर् इत्युक्ते व्यापादकः इति मया श्रुतं वर्तते, न जाने किं कथ्यते, तथापि व्यापादकः एव। अस्मिन् किं कर्तव्यम् इत्यपि न जाने। अत्र कील् सेबुटेज् किं लिखितं वर्तते, कील् इति कर्तव्यम् इति मन्ये। परं एनमेव अहं मारिष्यामि। अरे कुत्र गतः? अतीव शीघ्रतया चलति। अहो, एतावता शीघ्रतया तु मन्दं चलतु चलतु चलतु, त्वं इति भवान् त्वं तु चल इति भवति। अरे किं भवति भो? एवं करोमि, शेव पेज् इति न जाने किं भवति, परं करोमि।
एतावत् शीघ्रत्वेन किमर्थं भवति इति अहमपि न जाने। कुत्र सन्ति भो अन्यजनाः? अपरजनाः कुत्र गतवन्तः? स्वयमेव एवमत्र किं कर्तव्यं यत् कोऽपि वर्तते व्यापादकः स अपरं व्यापादयति यथा मया व्यापादितो वर्तते एकः किन्तु मतदानेनैव सिद्ध्यति यतोहि एवं यदि मतबाहुल्यं भवति तर्हि तत्रैव अहं बहिर्गमिष्यामि यदि एते जनाः ज्ञास्यन्ति यत् मया एव व्यापादितो वर्तते स तर्हि अत्र किं कर्तव्यं यद् बेङ्क् इत्यनेन व्यापादितम् इति संस्कृतेनैव लिखामि किमपि न भविष्यति आम् अस्तु अरे अरे बेङ्क् कुत्र अहम् एतस्य कृते करिष्यामि तावत् किं कथ्यते मतदानमिति षष्टि निमेषाणां षष्टि एव शेषाणि वर्तन्ते तत्र अरे भो कुतो विलम्बो भवति एषः हरितो वदति यत् हरितं वद् एतेन व्यापादितमिति मयापि चिन्तितं परम् इम्पोस्टर् इति व्यापादकस्तु अहमेव मया एव व्यापादितं परम् एतेन जानन्ति यत् मया व्यापादितम् एको जनो अवर्तत तत्र परं नाहं चिन्तयामि यत् तेन दृष्टं तद् यद् मया व्यापादितो वर्तते एष इति षोडशनिमिषाणि एव शेषाणि किं भविष्यति इति तु अहमपि न जाने पश्यामस्तावत् कथं किं भविष्यति अग्रे तावत् अस्तु अरे रे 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 गतोऽहं भो मतदानं तु मह्यमेव दत्तं गतोऽहं अस्तु तर्हि किं कर्तव्यम् अन्यत् एवमेव क्रीडितव्यं वर्तते इति तु ज्ञातं परं विफलीभूतोऽहं तस्य कृते किमपि न कर्तुं शक्यते विफलीभूतोऽहमिति जनाः फ वदन्ति फ इत्यस्य कृते तथापि किमपि स्यात् नमस्काराः सन्तु।